ओम सूर्याय नमः वाह्यामि स्थापयामि। ओम सूर्याय नमः वाह्यामि स्थापयामि। ओम चंद्रमसे नमः वाह्यामि स्थापयामि। ओम भौमाय नमः वाह्यामि स्थापयामि। ओम बुधाय नमः वाह्यामि स्थापयामि। ओम बृहस्पतये नमः वाह्यामि स्थापयामि। ओम शुक्राय नमः वाह्यामि स्थापयामि। ओम शनिश्चराय नमः वाह्यामि स्थापयामि। ओम राहवे नमः वाह्यामि स्थापयामि। ओम केतवे नमः वाह्यामि स्थापयामि। ओम ईश्वराय नमः वाह्यामि स्थापयामि। ओम उमाय नमः वाह्यामि स्थापयामि। ओम स्कंदाय नमः वाह्यामि स्थापयामि। ओम विष्णवे नमः वाह्यामि स्थापयामि। ओम ब्रह्मणे नमः वाह्यामि स्थापयामि। ओम इंद्राय नमः वाह्यामि स्थापयामि। ओम यमाय नमः वाह्यामि स्थापयामि। ओम कालाय नमः वाह्यामि स्थापयामि। ओम चित्रगुप्ताय नमः वाह्यामि स्थापयामि। ओम अग्नये नमः वाह्यामि स्थापयामि। ओम अदभ्यो नमः वाह्यामि स्थापयामि। ओम पृथिव्यै नमः वाह्यामि स्थापयामि। ओम नारायणाय नमः वाह्यामि स्थापयामि। ओम इंद्राय नमः वाह्यामि स्थापयामि। ओम इंद्राण्ये नमः वाह्यामि स्थापयामि। ओम प्रजापतये नमः वाह्यामि स्थापयामि। ओम सर्वेभ्यो नमः वाह्यामि स्थापयामि। ओम ब्रह्मणे नमः वाह्यामि स्थापयामि। ओम गणेशाय नमः वाह्यामि स्थापयामि। ओम दुर्गायै नमः वाह्यामि स्थापयामि। ओम वायवे नमः वाह्यामि स्थापयामि। ओम आकाशाय नमः वाह्यामि स्थापयामि। ओम अश्विभ्यां नमः वाह्यामि स्थापयामि। ओम वासवस्पतये नमः वाह्यामि स्थापयामि। ओम क्षेत्रपालाय नमः वाह्यामि स्थापयामि। ओम इंद्राय नमः वाह्यामि स्थापयामि। ओम अग्नये नमः वाह्यामि स्थापयामि। ओम यमाय नमः वाह्यामि स्थापयामि। ओम निरुताय नमः वाह्यामि स्थापयामि। ओम वरुणाय नमः वाह्यामि स्थापयामि। ओम वायवे नमः वाह्यामि स्थापयामि। ओम सोमाय नमः वाह्यामि स्थापयामि। ओम ईशानाय नमः वाह्यामि स्थापयामि। ओम ब्रह्मणे नमः वाह्यामि स्थापयामि। ओम अनंताय नमः वाह्यामि स्थापयामि। ओम भूर्भुवः स्वः सूर्याद्यवह्निग्रहमण्डलदेवताभ्यो नमो नमः। सुप्रतिष्ठिता वरदाः भवतु। ओम श्रीमद्भैरवाय नमः वाह्यामि स्थापयामि। ओम शंभो भैरवाय नमः वाह्यामि स्थापयामि। ओम नीलकंठ भैरवाय नमः वाह्यामि स्थापयामि। ओम विशाल भैरवाय नमः वाह्यामि स्थापयामि। ओम मार्तंड भैरवाय नमः वाह्यामि स्थापयामि। ओम मनप्रभ भैरवाय नमः वाह्यामि स्थापयामि। ओम सच्छंद भैरवाय नमः वाह्यामि स्थापयामि। ओम सिद्धांग भैरवाय नमः वाह्यामि स्थापयामि। ओम खेचर भैरवाय नमः वाह्यामि स्थापयामि। ओम संहार भैरवाय नमः वाह्यामि स्थापयामि। ओम विरूप भैरवाय नमः वाह्यामि स्थापयामि। ओम विरूपाक्ष भैरवाय नमः वाह्यामि स्थापयामि। ओम ज्ञानारूपधर भैरवाय नमः वाह्यामि स्थापयामि। ओम वराह भैरवाय नमः वाह्यामि स्थापयामि। ओम रुरु भैरवाय नमः वाह्यामि स्थापयामि। ओम कुंदवर्ण भैरवाय नमः वाह्यामि स्थापयामि। ओम सुगात्र भैरवाय नमः वाह्यामि स्थापयामि। ओम उन्मत्त भैरवाय नमः वाह्यामि स्थापयामि। ओम मेघनाद भैरवाय नमः वाह्यामि स्थापयामि। ओम मनोवेग भैरवाय नमः वाह्यामि स्थापयामि। ओम क्षेत्रपाल भैरवाय नमः वाह्यामि स्थापयामि। ओम विशापहार भैरवाय नमः वाह्यामि स्थापयामि। ओम निर्भय भैरवाय नमः वाह्यामि स्थापयामि। ओम विगित भैरवाय नमः वाह्यामि स्थापयामि। ओम प्रेत भैरवाय नमः वाह्यामि स्थापयामि। ओम लोकपाल भैरवाय नमः वाह्यामि स्थापयामि। ओम गदाधर भैरवाय नमः वाह्यामि स्थापयामि। ओम वज्रहस्त भैरवाय नमः वाह्यामि स्थापयामि। ओम महाकाल भैरवाय नमः वाह्यामि स्थापयामि। ओम प्रचंड भैरवाय नमः वाह्यामि स्थापयामि। ओम अजय भैरवाय नमः वाह्यामि स्थापयामि। ओम अनंतक भैरवाय नमः वाह्यामि स्थापयामि। ओम भ्रामक भैरवाय नमः वाह्यामि स्थापयामि। ओम संहार भैरवाय नमः वाह्यामि स्थापयामि। ओम कुलपाल भैरवाय नमः वाह्यामि स्थापयामि। ओम चंडपाल भैरवाय नमः वाह्यामि स्थापयामि। ओम प्रजापाल भैरवाय नमः वाह्यामि स्थापयामि। ओम रक्तांग भैरवाय नमः वाह्यामि स्थापयामि। ओम मेघावीक्षण भैरवाय नमः वाह्यामि स्थापयामि। ओम अरुण भैरवाय नमः वाह्यामि स्थापयामि। ओम प्रजापाल भैरवाय नमः वाह्यामि स्थापयामि। ओम कुंडल नेत्र भैरवाय नमः वाह्यामि स्थापयामि। ओम मंत्रनाथ भैरवाय नमः वाह्यामि स्थापयामि। ओम रुद्र पितामह भैरवाय नमः वाह्यामि स्थापयामि। ओम विष्णु भैरवाय नमः वाह्यामि स्थापयामि। ओम कटुकनाथ भैरवाय नमः वाह्यामि स्थापयामि। ओम भूतनाथ भैरवाय नमः वाह्यामि स्थापयामि। ओम भेताल भैरवाय नमः वाह्यामि स्थापयामि। ओम त्रिनेत्र भैरवाय नमः वाह्यामि स्थापयामि। ओम त्रिपुरांतक भैरवाय नमः वाह्यामि स्थापयामि। ओम वरद भैरवाय नमः वाह्यामि स्थापयामि। ओम पर्वतवास भैरवाय नमः वाह्यामि स्थापयामि। ओम शशिकलभूषण भैरवाय नमः वाह्यामि स्थापयामि। ओम सर्वभूत हृदय भैरवाय नमः वाह्यामि स्थापयामि। ओम घोरशाय भैरवाय नमः वाह्यामि स्थापयामि।
ओम भयंकर भैरवाय नमः स्थापयामि। ओम भुक्ति मुक्ति प्रद भैरवाय नमः स्थापयामि। ओम कालाग्नि भैरवाय नमः स्थापयामि। ओम महारुद्र भैरवाय नमः स्थापयामि। ओम भयानक भैरवाय नमः स्थापयामि। ओम दक्षिणमुख भैरवाय नमः स्थापयामि। ओम भीषण भैरवाय नमः स्थापयामि। ओम क्रोध भैरवाय नमः स्थापयामि। ओम सुख संपत्तिदायक भैरवाय नमः वहयामि स्थापयामि। सुप्रतिष्ठिता वरदाः भवतः। स्थापयामि। सुप्रतिष्ठिता वरदाः भवतः। चलो હવે ફરીથી હાથમાં બે દાણા ચોખાના લઈ લો। બધાય ભગવાનને એક સાથે બધાય ઉપર થોડા થોડા બબે દાણા ચોખાના વધાવી જાજો। ઓમ ભૂર્ભુવસ્વ આવાહનાંતે અક્ષાન સમર્પયામિ। હાથમાં फूल अथवा तो फूलनी पाखड़ियों लई लो। बधाए भगवानने बेसवा माटे आसन आपवाना। बे त्रण फूल लई लो अने पाखड़ी कर नाखो। ओम मूर्ख एतद्गो सर्वञ्जल भूतञ्च च भाव्यं मा उतामृतत्वशेषानो जदन्येनातिरोहते। भगवान ने बेसवा माटे आसन अर्पण करवाना। भगवान ने प्रार्थना करवानी कि आज पुष्प छे आने तमे सोना रूपी आसन समझी आ पुष्प पर विराजमान थाओ। ओम भूर्भुवस्व स्वागत मंत्र आवाहित देवताभ्यो नमो नमः। आसनान्ते पुष्पासनं समर्पयामि। ભગવાનની મૂર્તિ આપણે એક એક ભગવાનનો એક એક નામ લઈ એમને આવાહન આપ્યું। હવે ભગવાનની પૂજા કરવાની છે તો ભગવાનના પગ ધોતા હોઈએ એવો ભાવ કરી જવાનો। એક ચમચી ભરી છે એમાંથી બધાય ઉપર થોડું થોડું ચડાવવાનું અને છેલ્લે જે વધે એ ભગવાન શિવજી ઉપર। ક્ષેત્રપાળ ભગવાનની શિવજીની મૂર્તિ ત્યાં લઈ ગયો। માતાજીની વચ્ચેના शिवजी ने पीली बाजू ले लो। चलो एक चमची पानी ने भरी राखजो। भगवान ना आप करी जवानो। ओम वेदाभ्यानस्य महिमानो ध्यायाश्च पूरुखः पादोषेहा भवत् पुनः। ओम भूर्भुवस्व आवाहित स्थापित देवताभ्यो नमो नमः। पाद्योः पाद्यजलं समर्पयामि। फरी एक पानी ने चमची पकड़ी राखजो। एनी अंदर चंदन नो तिलक करी जवानो। भगवान ने अर्घ्य आपता होय एवो भाव करी जवानो। ओम त्रिपादोर्ध्व उदयित पुरुखः पादोस्येहा भवत् पुनः। ततो पिखवं विक्रामच्छासनानशने अभि। ओम भूर्भुवस्वावाहित स्थापित देवताभ्यो नमो नमः। हस्त्योः अर्घ्यजलं समर्पयामि। फरी एक पानी ની ચમચી પકડી રાખવાની। ઓમ તવ પિરાદધાજત પિરાજો અધિપુરુખઃ સજાતો અત્યરિચર પશ્ચાત ભૂમિ મધોપુરઃ। ઓમ ભૂર્ભુવસ્વ આવાહિત સ્થાપિત દેવતાભ્યો નમો નમઃ। આચમન્યોઃ આચમન્યજलं સમર્પયામિ। ફરી એક પાણી ની ચમચી પકડવાની। ભગવાનને સ્નાન કરાવતા એવો ભાવ કરી જવાનો। ओम तस्माद्यग्नात् सर्वहूतः संभृतं मृगदाज्यं वसोस्तांष्टकरे पायुभ्यानारण्याग्राम्यस्तजे। ओम भूर्भुवस्वावाहित स्थापित देवताभ्यो नमो नमः। स्नान्यजलं समर्पयामि। पंचामृत वाली वाटकी लई लो। एमांथी चमची बारे काढी लो। डायरेक्ट वाटकी थी ने चढ़ावता हो। बधाय भगवान ऊपर थोड़ी थोड़ी धारा करी लो। चढ़ावता हो। ओम पंचनद्यः सरस्वतीमभियन्देशश्रोदधः सरस्वती तु पञ्चदशो देशे भवत्सरिता। पयः पृथिव्यां वय औषधीषु पयो दिभ्यन्तरिक्षे पयो धाः पयस्वतेः प्रदिशः सन्तु मह्यम्।
ओम भूर्भुवस्सुः आवाहित स्थापित देवताभ्यो नमो नमः मिलित पंचामृत स्नानं समर्पयामि ओम भूर्भुवस्सुः स्वागत मंत्रेभ्यो देवेभ्यो नमो नमः मिलित पंचामृत स्नानं समर्पयामि ओम भूर्भुवस्सुः आवाहित स्थापित देवताभ्यो नमो नमः मिलित पंचामृत स्नानान्ते शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते शुद्धाचमनीय जलं समर्पयामि सुनाते अग्गोषुः प्रचदाम्बरुखाम्बरुः गन्धस्ते सोममवधुमदा यरशो अर्जुतः ओम भूर्भुवस्सुः आवाहित स्थापित देवताभ्यो नमो नमः ऊर्ध्वर्त्न स्नानं समर्पयामि गन्धोर्ध्वर्त्न स्नानं समर्पयामि बे चमची पानी नहीं चढ़ावी जाओ गन्धोर्ध्वर्त्न स्नानान्ते शुद्धोदक स्नानं समर्पयामि शुद्धोदक स्नानान्ते शुद्धाचमनीय जलं समर्पयामि ओम भक्ति चंदन चोखा वालों पुष्प करेंगे ओम भूर्भुवस्सुः पूर्व पूजारार्धे गंधाक्षतपुष्पाणिं समर्पयामि एक चमची पाणीनी बगड़ी राखजो अनेन पंचामृतादि स्नानांगभूता आवाहित स्थापित देवताः प्रियतान्नममानि च હવે તમે જે પુષ્પ ચડાવી તો એ પુષ્પ પાછું લ્યો બંને આંખે અડાડો સૂંઘો તમારા હૃદયને સ્પર્શ કરાવો પછી બેનને આપી દો તમારે બેન બંને આંખે અડાડવાનું સૂંઘવાનું તમારા હૃદયને સ્પર્શ કરાવી તમારી જે હાથ ધોવાની થાળી છે ત્યાં મૂકી દો અને બંને જણા હાથ ધોઈ નાખો હસ્તં પ્રક્ષાલ્ય पुष्प करी भगवान करे मुके जाओ ओम पुनः अभिषेकार्भे गंधाक्षतपुष्पाणिं समर्पयामि वे आज पाणीनो लोटो छे ई लोटो लई लो हाथमां भगवान गणपतिनी मूर्ति ऊपर एकदम झीणी झीणी धारा करतो रहेવાનો ત્રાસ ભરાઈ ન જાય એનું ધ્યાન રાખવાનું તમારે બેન હાથ અડાડી રાખવાનો बोलिए श्री गजानंद गणपति महाराज की जय ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हरतासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं हृतं वच्मि सत्यं वच्मि अवत्वं मामव वक्तारमव श्रोतारमव दातारमव धातारमवानुचानमव शिष्यम् पश्चातातव पुरस्तातवोत्तरादात् दक्षिणादात् चोर्ध्वादात् सर्वतो मां पाहि पाहि समत्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगिदं तत्त्वोजायते सर्वं जगिदं तत्त्वतिष्ठति सर्वं जगिदं त्वयलेमेष्यति सर्वं जगिदं त्वय प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारैव पदानि त्वं गुणत्रयादीनः त्वमस्थात्रयादीनः त्वं देहत्रयादीनः त्वं कालत्रयादीनः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं विनोध्यायन्ते नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरो गणादिन् पूर्वमच्चार्य वर्णादिस्तदनन्तरम् अनुस्वार परतर अद्यन्दुरुष्टम् तारेण रुद्धमेत्तत्वमनुस्वरूपं विकारः पूर्वरूपमकारो मध्यरूपमनुस्वारश्चण्डरूपम् इन्दुरुत्तररूपं नादासन्धानं संविदा सन्देः क्षयशाग्रेश विद्यागणगणिजे नित्यदिकायदन्तः गणपतिर्देवतां
गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं पुष्कधारिणां रद्यं जगृतमस्ते पित्राणं पुष्कध्वजं रक्तं लम्बोदरं सुर्पाकर्णकं रक्तवाससां रक्तगन्धानुरिक्तं गमरक्तपुष्पेषु पूजितं भक्तानुकमलं देवं जगत्कारणं कुततमाविर्भूतद्वशुद्धादुःखकृते प्रसादपरम् एवं ध्यायन्यो नित्यं स योगिनां परः नमो भ्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशने शिवसुताय श्रीवन्द्यमूर्तये नमो नमः गणपतये नमो नमः। की जय। ओम हिरण्याभरणं हरणे सुवर्ण रजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं ध्यातवेदो आवह ताम आवह ध्यातवेदो लक्ष्मीमनभगामिनीं यस्यां हिरण्यविन्दयं गामस्वं पुरुषानः अश्वपूर्वां रथमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीमान् देवी रजूषणां कांसोस्मितां हिरण्यं प्राकारां मद्राज्वलन्ते तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां कामिहोपह्वये श्रियां चन्द्रां प्रभासां यशसाज्वलन्तीं श्रियं लोके देवजुष्टां दारां तां पद्मनिमें शरणमहं प्रपद्ये लक्ष्मीर्मेण स्थितां त्वं वृणे आदित्यवर्णे तपसोदिजाते वनस्पतिस्तव वृक्षोदविहुवः तस्य फलानि तपसानुजन्तो महायन्तराजश्च बाह्य अलक्ष्मीः उपैतो मादेवसकः कीर्तिश्च मणिना सह प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे चुत्पिपाशं फलं ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमासवृद्धिं च सर्वानिर्गुण मे गृहात् गन्धद्वारां दुरादरसां नित्यपुष्टां गरीषिणीम् ईश्वरीं सर्वभूतानां दामिहोपह्वये श्रियाम् मनसा कामाकुतिं भाता सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रेयतां यशा कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिने आपसृजन्तु स्निग्धानि चिक्लीदा वसमे गृहे नीचदेवीं मातरं श्रियं वासय मे कुले आद्रं पुष्करिणीं पुष्णीं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं ध्यातवेदो महावः आद्रं यः करिणीं यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्मयीं लक्ष्मीं ध्यातवेदो महावः ताम आवह ध्यातवेदो लक्ष्मीमनभगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वामिन्देयं पुरुषानः यः सुते प्रयतो भूत्वा जुहुव्या तज्जमन्तहं सुप्तं पञ्चदशर्चं च श्रीकामः शततं जपेत् श्रीकामः शततं जपेत्। ओमद्भ्यासंहृतः पृथिव्यैरसाश्च मणः समवर्तताग्रे तस्य त्वष्टाभिदद्रूपमेति तन्नर्तस्य देवत्वमाजानमग्ने वेदाहमेतं गुरुखं महान्तमादित्यवर्णन् तमसः परस्तात् तमेव विदित्वाति मृत्युर्मेति नान्यः पन्थः विद्यते जनाय प्रजापतिश्चरति गर्भे जायमानो बहुधा विजायते तस्य योनिं परिपश्योजो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तद्ब्रुवन्ना यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा अशन्वसे श्रेष्ठते लक्ष्मीश्च वन्या वहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिन् ध्यातं कृष्णन्निखाण मम इखाण सर्वलोकं म इखाण अस्तु मृदाभिषेकः अस्तु मृदाभिषेकः अस्तु मृदाभिषेकः। महेन्द्र तनया ब्रह्मण्वती वेदिका नेत्रवती महाशूलनदी ख्याता जया गहन
सुमतये कर्णादमावृत्तारौद्रानभोरूपाः पार्जन्याः। પૂજા કરી એ નિમિત્તે નાળા છેડીનું વસ્ત્ર જે રીતે આપણે હાર પહેરાવીએ એવી રીતે પહેરાવતા હોય. ચાલો. ઓમ સર્વભૂષાધિકે સૌમ્યે લોકલજ્જા નિવારણે મયોપપાદિતે તુભ્યં વાશસી પ્રતિગૃહ્યતા. ઓમ ભૂર્ભુવસ્વ આવાહિત સ્થાપિત દેવતાભ્યો નમો નમઃ. વસ્ત્રાંતે રક્તસૂત્રં સમર્પયામિ. ओम सर्वभूषाधिके सौम्ये लोकलज्जा निवारणे मयोपपादिते तुभ्यं वाससी प्रतिगृह्यता. ओम भूर्भुवस्व आवाहित स्थापित देवताभ्यो नमो नमः. वस्त्रं समर्पयामि. त्रिगुणं देवतामयम् उपवीतं मया दत्तं गृहाणः परमेश्वर. ओम भूर्भुवस्व आवाहित स्थापित देवताभ्यो नमो नमः. यज्ञोपवीतं समर्पयामि. एक चमची रसમાં પાણી મૂકી દેજો. यज्ञोपवीतान्ते आचमनीय जलम समर्पयामि. બધાય ભગવાનને કંકુ અને ચંદનના તિલક કરી દો. ओम त्वां गंधर्वाय खनौस्त्वां इन्द्रजत्वां बृहस्पतिः त्वामोखधे सोमो राजाभ्यद्भान्यक्ष्माद्यमुच्यत. श्रीखण्डं चन्दनं दिव्यं गन्धाद्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यता. गन्धद्वारा दुराधर्षा नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपद्वये श्रिया. ओम भूर्भुवस्व आवाहित स्थापित देवताभ्यो नमो नमः. गन्धं समर्पयामि. जी भगवान ने कंकुना तिलक करी जवाना. ओम त्वां गन्धर्वाय खनौस्त्वामिन्द्रजित्वां बृहस्पतिः त्वामोखधे सोमो राजाभ्यद्भान्यक्ष्माद्यमुच्यत. ओम भूर्भुवस्व आवाहित स्थापित देवताभ्यो नमो नमः. गन्धं समर्पयामि.